भगवद्गीता। श्रीमद्भगवद्गीता। अथ नवमोऽध्यायः। अथ नवमोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। इदं तु ते गुह्यतमम्। इदं तु ते गुह्यतमम्। प्रवक्ष्याम्यनसूयवे। प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितम्। ज्ञानं विज्ञानसहितम्। यज्ञात्वा मोक्ष्यसे शुभात्। यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यम्। राजविद्या राजगुह्यम्। पवित्रमिदमुत्तमम्। पवित्रमिदमुत्तमम्। प्रत्यक्षावगमं धर्म्यम्। प्रत्यक्षावगमं धर्म्यम्। सुसुखं कर्तुमव्ययम्। सुसुखं कर्तुमव्ययम्। अश्रद्धधानाः पुरुषा। अश्रद्धधानाः पुरुषा। धर्मस्यास्य परन्तप। धर्मस्यास्य परन्तप। अप्राप्य मां निवर्तन्ते। अप्राप्य मां निवर्तन्ते। मृत्युसंसारवर्त्मनि। मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वम्। मया ततमिदं सर्वम्। जगदव्यक्तमूर्तिना। जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि। मत्स्थानि सर्वभूतानि। न चाहं तेष्वस्थितः। न चाहं तेष्वस्थितः। न च मत्स्थानि भूतानि। न च मत्स्थानि भूतानि। पश्य मे योगमैश्वरम्। पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो। भूतभृन्न च भूतस्थो। ममात्मा भूतभावनः। ममात्मा भूतभावनः। यथाकाशस्थितो नित्यम्। यथाकाशस्थितो नित्यम्। वायुः सर्वत्र गोमहान्। वायुः सर्वत्र गोमहान्। तथा सर्वाणि भूतानि। तथा सर्वाणि भूतानि। मत्स्थानीत्युपधारय। मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय। सर्वभूतानि कौन्तेय। प्रकृतिं यान्ति मामिकाम्। प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि। कल्पक्षये पुनस्तानि। कल्पादौ विसृजाम्यहम्। कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य। प्रकृतिं स्वामवष्टभ्य। विसृजामि पुनः पुनः। विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्नम्। भूतग्राममिमं कृत्स्नम्। अवशं प्रकृतेर्वशात्। अवशं प्रकृतेर्वशात्। न च मां तानि कर्माणि। न च मां तानि कर्माणि। निबध्नन्ति धनञ्जय। निबध्नन्ति धनञ्जय। उदासीनवदासीनम्। उदासीनवदासीनम्। असक्तं तेषु कर्मसु। असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः। मयाध्यक्षेण प्रकृतिः। सूयते सचराचरम्। सूयते सचराचरम्। हेतुनानेन कौन्तेय। हेतुनानेन कौन्तेय। जगद्विपरिवर्तते। जगद्विपरिवर्तते। अवजानन्ति मां मूढा। अवजानन्ति मां मूढा। मानुषीं तनुमाश्रितं। मानुषीं तनुमाश्रितं। परं भावमजानन्तो। परं भावमजानन्तो। मम भूतमहेश्वरम्। मम भूतमहेश्वरम्। मोघाशामोघकर्माणो। मोघाशामोघकर्माणो। मोघज्ञानाविचेतसः। मोघज्ञानाविचेतसः। राक्षसीमासुरीं चैव। राक्षसीमासुरीं चैव। प्रकृतिं मोहिनीं श्रिताः। प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ। महात्मानस्तु मां पार्थ। दैवीं प्रकृतिमाश्रिताः। दैवीं प्रकृतिमाश्रिताः। भजन्त्यनन्यमनसो। भजन्त्यनन्यमनसो। ज्ञात्वा भूतादिमव्ययम्। ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां। सततं कीर्तयन्तो मां। यतन्तश्च दृढव्रताः। यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या। नमस्यन्तश्च मां भक्त्या। नित्ययुक्ता उपासते। नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये। ज्ञानयज्ञेन चाप्यन्ये। यजन्तो मामुपासते। यजन्तो मामुपासते। एकत्वेन पृथक्त्वेन। एकत्वेन पृथक्त्वेन। बहुधा विश्वतोमुखम्। बहुधा विश्वतोमुखम्। अहं क्रतुरहं यज्ञः। अहं क्रतुरहं यज्ञः। स्वधाहमहमौषधम्। स्वधाहमहमौषधम्। मन्त्रोऽहमहमेवाज्यम्। मन्त्रोऽहमहमेवाज्यम्। अहमग्निरहं हुतम्। अहमग्निरहं हुतम्। पिताहमस्य जगतो। पिताहमस्य जगतो। माता धाता पितामहः। माता धाता पितामहः। वेद्यं पवित्रमोङ्कार। वेद्यं पवित्रमोङ्कार। ऋक्सामयजुरेव च। ऋक्सामयजुरेव च। गतिर्भर्ता प्रभुः साक्षी। गतिर्भर्ता प्रभुः साक्षी। निवासः शरणं सुहृत्। निवासः शरणं सुहृत्। प्रभवः प्रलयस्थानम्। प्रभवः प्रलयस्थानम्। निधानं बीजमव्ययम्। निधानं बीजमव्ययम्। तपाम्यहमहं वर्षम्। तपाम्यहमहं वर्षम्। निगृह्णाम्युत्सृजामि च। निगृह्णाम्युत्सृजामि च। अमृतं चैव मृत्युश्च। अमृतं चैव मृत्युश्च। सदसच्चाहमर्जुन। सदसच्चाहमर्जुन। त्रैविद्या मां सोमपाः पूतपापा। त्रैविद्या मां सोमपाः पूतपापा। यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते। ते पुण्यमासाद्य सुरेन्द्रलोकम्। ते पुण्यमासाद्य सुरेन्द्रलोकम्। अश्नन्ति दिव्यान् दिवि देवभोगान्। अश्नन्ति दिव्यान् दिवि देवभोगान्।